मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि वञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैन पश्यन्तात्मानवस्थितं जग्मो प्राकृतात्मानो नञ्यः पश्यन्ति चेतसः कामाविस्पजभूतानि धारयामहमोजसा पुष्णामि चौषधि सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानस्तमायुक्ता वजमन्यं चतुर्विधं सर्वश्चाहं हृदि सन्निविष्टो मतस्पति ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेद्यो मामेव वसङ्गोढो जानाति पुरुषोत्तमा स सर्वभि भजति मां सर्वभावेन भारत इति गुह्यते।